ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅಯಂ ಅತ್ರ ವಿದ್ಯತೆ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಆರ್ತಾನಾಮಾರ್ತಿಹಂತಾರಂ ಭೀತಾನಾಂ ಭಯನಾಶನಂ ದ್ವಿಷತಾಂ ಕಾಲದಂಡಂತಂ ರಾಮಚಂದ್ರಂ ನಮಾಮ್ಯಹಂ. एतस्य श्लोकस्य पदविच्छेदः एवं भवेत्. आर्तानाम् आर्तिहन्तारं भीतानां भयनाशनं द्विषतां कालदण्डं तं रामचन्द्रं नमामि अहं नमाम्यहं यण्सन्धिः. एतस्य अन्वयम् इदानीं पश्यामः. आर्तानाम् आर्तिहन्तारं भीतानां भयनाशनं द्विषतां कालदण्डं तं रामचन्द्रम् अहं नमामि. एतस्य अयं भावार्थः विद्यते. संस्कृतभाषया स्वच्छं जानीमः. अहं रामचन्द्रं नमामि. यः चन्द्रः इव अत्यन्तसुन्दरः वर्तते सः रामचन्द्रः, तं रामचन्द्रम् अहं वन्दे प्रणमामि. सः कीदृशः वर्तते? सः आर्तानाम् आर्तिहन्ता अस्ति. ये दुःखिताः पीडिताः सन्ति तेषां दुःखनिवारणं करोति. आर्तिहन्ता अस्ति, दुःखनिवारकः अस्ति, दुःखनाशकः अस्ति, पीडानाशकः अस्ति. तम् आर्तिहन्तारं रामचन्द्रम् अहं नमामि. पुनश्च कीदृशः सः? भीतानां भयनाशनः. अर्थात् ये भीताः सन्ति, संसारदुःखेषु मग्नाः, ये दुष्टैः पीडिताः, पुनश्च दुष्टेभ्यः भीताः, राक्षसेभ्यः भीताः सन्ति, तेषां भयं नाशयति. अतः सः भयनाशकः अस्ति. तं भयनाशनम् अहं रामं नमामि. पुनश्च सः कीदृशः? द्विषतां कालदण्डः अस्ति. ये वैरिणः सन्ति, वैरिणः इत्युक्ते ये वेदं विरुद्ध्य अथवा देवान् विरुद्ध्य, अस्माकं वैदिकसम्प्रदायं विरुद्ध्य द्वेषिणः भवन्ति अथवा शत्रवः भवन्ति. सज्जनानां सत्कार्याणां द्वेषिणः भवन्ति, दुष्टाः शत्रवः भवन्ति. तेषां कृते कालदण्डः इव एषः व्यवहरति. अथवा यमस्य दण्डः इव, यमस्य धर्मदण्डः इव एषः धर्मं स्थापयति. अतः दुष्टानां कृते एषः कालदण्डः इव अस्ति. तादृशं श्रीरामचन्द्रम् अहं नमामि इति एका सुन्दरी प्रार्थना अत्र विद्यते. अयञ्च श्लोकः अनुष्टुप् छन्दसि वर्तते. एकवारं गायाम. आर्तानामार्तिहन्तारं भीतानां भयनाशनं द्विषतां कालदण्डं तं रामचन्द्रं नमाम्यहम्. एनं श्लोकं कण्ठपाठं कुर्वन्तु. शुभमस्तु. धन्यवादः.